हरि ओम्। आरो सूर्य श्रोतॄणां सर्वेषां स्वागतं। सर्वेभ्यः नमः। व्यास विरचित महाभारतान्तर्गत विष्णु सहस्रनाम स्तोत्रम्। एतस्यापि प्रतिपदार्थं पूर्वं वयं कृतवन्तः। तत्र मम विद्यार्थिनः पृष्टवन्तः इति। तत्र कोविड समये एतस्य मुद्रणम् आसीत्। तस्यापि कानिचन सेलेक्टेड् आडियोस् अत्र आरोसूर्य मध्ये अप्लोड् कुर्वन्तः स्मः। एतदपि उपयोगं कुर्वन्तु इति प्रार्थये। एतस्य मूलं शङ्करभाष्यं, किन्तु एत अर्थकथनसमये व्याकरणविषये किमपि विशेष अवधानं किमपि नासीत्। बालाः सरलसंस्कृतेन एतस्य अवगमनं प्राप्नुयुः, ते अवगच्छन्तु इति एव प्रयत्नः आसीत्। अतः तेलुगु वाळ्ळु कूडा यत्किञ्चित् संस्कृतज्ञानम् अस्ति चेदपि ఏమాత్రం సంస్కృత జ్ఞానం ఉన్నవాళ్ళు కూడా ఇది అర్థం చేసుకోగలరు, వాళ్ళు కూడా వినే ప్రయత్నం చేయొచ్చు. అందుకని ఈ విష్ణు కానీ అద్భుతంగా ఉందండి ఇది కూడా. అందుకని విష్ణు సహస్రనామ స్తోత్రం కూడా అందరూ కూడా ఆదరిస్తే చాలా బాగుంటుంది. శంకరాచార్యులు గారి భాష్యం ఆధారంగా చేసుకున్నాం కనుక ఇందులో అక్కడక్కడ ఉపనిషత్తుల విషయం, వేద విషయాల్లో కూడా చర్చలు వచ్చాయి. శృతి స్మృతి రెండు కూడా తలుచుకుంటూ చేశాము. కాకపోతే పిల్లలతోటి చర్చిస్తూ జరిగినట్టుగా ఉంటాయి. అక్కడక్కడ కొంచెం ఏదో కాస్త వినోదంగా మాట్లాడుకున్నవి ఉంటాయి, వాళ్ళు అడిగిన వాటికి సందేహాలు నివృత్తి చేసినవి ఉంటాయి. అందుకని సాధారణంగా ఇది కూడా అందరూ కూడా ఆస్వాదించగలరు, మీ అందరికీ ఉపయోగపడాలి అని కోరుకుంటూ ఇది కూడా పంపిస్తున్నాము. శ్రద్ధగా వినగలరు. నమో నారాయణాయ. వసుర్వసుమనాః సుమనాః సత్యః సమాత్మా సంహితః సమః అమోఘః పుండరీకాక్షః వృషకర్మా వృషాకృతిః. తత్ పూర్వమాగతం వృషాకపిः तत्रैव सर्वमपि अत्रापि इतोपि पदद्वयम् आगच्छदस्ति, पश्यामः. वसुः इत्युक्ते अत्र वसति, सर्वत्र वसति इति एकः अर्थः. वसुः इति शब्दस्य धनम् इति अपि अर्थः अस्ति. तत् अपि एकम् अर्थान्तरम्. ओके, तर्हि वसुमनाः इत्युक्ते वसुः इत्युक्ते चिन्तितं तत्र सर्वत्र अस्ति इति. तादृशः तत्र मनाः इत्युक्ते विशिष्ट मनः, प्रशस्तः मनः तस्य अस्ति इति वसुमनाः. सत्यः, सत्यस्वरूपः. समात्मा इत्युक्ते सर्वत्र समान आत्मवान्, समात्मा. असंमितः इत्युक्ते अर्थसमूहेषु सः तस्य मापनं कर्तुं न शक्यते. अर्थः इत्युक्ते किं? पदार्थः इत्युक्ते अत्र लौकिकविषयैः मेटीरियल् वस्तूनि स्वीकृत्य तस्य मेजर्मेंट कर्तुं वयं न शक्नुमः. ओके, समः इत्युक्ते समानः एव. इतोपि विशेष अर्थः कः इत्युक्ते तस्मिन् कोऽपि विकारः नास्ति, कोऽपि अन्यथा तत्र भावः तस्मिन् न भवति. पुण्डरीकाक्षः, पश्यतु, एकः एव शब्दः संस्कृते भिन्न भिन्न अर्थाः भवन्ति. अतः सन्दर्भानुगुणम् अस्माभिः अर्थः स्वीकरणीयः भवति. पुण्डरीकाक्षः इत्युक्ते वयं पूर्वं किं पठितवन्तः? पुण्डरीकसदृश नेत्राणि इति किल? पद्मसदृश पद्माक्षि इव पुण्डरीकाक्षः इति पठितम्. अत्र किं वदति? पुण्डरीकाक्षः इत्युक्ते हृदयम् एव तस्य पुण्डरीकम्. ओके, पुण्डरीकसदृश हृदयं तस्य अस्ति इति. इत्युक्ते
अत्र तत्र समानार्थः कथं भवति इत्युक्ते अत्र अक्षा इति अक्षी इति नेत्रम् इति अर्थः न स्वीकृतः, वक्षस्थलम् इति अर्थं स्वीकृतवान्। ओके, तस्य हृदये पुण्डरीकम् अस्ति इति। तत्र हृदये नाभितः पुण्डरीकम् इति पूर्वं तत्र पठितं। हृदये पुण्डरीकम् इत्युक्ते यदि अन्तः अस्माकम् अन्तः किं किम् अस्ति इति वयं जानीमः तर्हि हृदयस्थाने भक्तिः इति वदन्ति, इत्युक्ते सर्वमपि प्रेम। ओके, तदेव तत्र नाभिस्थाने जननम्, अतः तत्र उदरस्थानं नाभिस्थानतः जन्म अभवत्, अतः तत्रापि पुण्डरीकः इति पद्मम् इति वयं पठितवन्तः, अत्रापि पद्मम् इति वयं पुण्डरीकम् इति वयं पठन्तः स्मः। वृषकर्म, वस्तुतः वृष इति शब्दस्य धर्मः इति वयं पूर्वं पठितवन्तः। वृषा कपिः इत्यत्र धर्मस्वरूपः इति। वृषकर्म इत्युक्ते धर्मप्रधान कर्म करोति इति। सर्वमपि सः करोति इत्युक्ते सः एव करोति इति न, अस्माकं सर्वेषाम् अन्तः अपि सः एव भगवान् अस्ति, अतः अस्मासु स्थित्वा सः करोति। एतत् ज्ञानम् आवश्यकम् इति भगवद्गीता वदति। अत्र केवलं वयं प्रतिपदार्थं पठामः, सर्वत्र सः अस्ति इति। ओके, तत्र किं वदति, तस्य स्थानं प्राप्तुं प्रयत्नं करोतु इति सः एक्शन् सर्वमपि भगवद्गीतायां वदति। अतः अत्र वृषकर्म इत्युक्ते धर्मप्रधान कर्म करोति। वृषाकृतिः, तस्य आकृतिः एव धर्मः। ओके, विग्रहवान् श्रीरामस्य विषये वदन्ति विग्रहवान् धर्मः इति। अत्रापि तस्य आकृतिः एव धर्म स्वरूपः, आकृतिः एव धर्मः इति। यदि समयः अस्ति शङ्करभाष्यम् अहम् अनन्तरं वदामि। अत्र केषाञ्चन पदानां कृते विशेषार्थः अस्ति, पश्यामः। वसुः वसुमनाः, वसुः सर्वव्यापि सर्वभूतेषु अस्ति। वसु मनाः प्रशस्त मनः तस्य अस्ति। सत्यः सत्यस्वरूपः। सम आत्मा इत्युक्ते सर्वेषु समान आत्मा, आत्मा पर्यवेक्षकः, सर्वेषु सर्वत्र अपि समान आत्मवान् अस्ति। एकस्मिन् अधिकम् एकस्मिन् अल्पम् इति नास्ति इति। ओके, समः इत्युक्ते तस्मिन् कोऽपि विकारः नास्ति। अनन्तरम् अमोघः, अमोघः पूर्वं गतं स्यात्। अमोघः, अमोघः इत्युक्ते किं? मोघः इत्युक्ते कदाचित् विफलम्, अमोघः इत्युक्ते वैफल्यं नास्ति, फेल्यूर् नास्ति। तादृशः किं? सः किमपि सङ्कल्पं यदि करोति, सङ्कल्पस्य कदापि तत्र च्युतिः न भवति इति। पुण्डरीकाक्षः, पुण्डरीकः एव तत्र वक्षस्य हृदये पुण्डरीकः तस्य अस्ति इति। इत्युक्ते पद्मात् पुण्डरीकात् तस्य हृदयं पुण्डरीकसदृशम्। ओके, पुण्डरीकसदृश हृदयात् सृष्टिं सर्वं पश्यति। अत्र विषयद्वयं पश्यतु। पद्मं पुण्डरीकम् इति पुष्पमेव जगत्कारणम् इति वयं पठितवन्तः, तदपि हृदयम् इति वदति। हृदयस्थानम् इत्युक्ते प्रेम, आर्द्रता इत्युक्ते कश्चित् अभिमानः, अभिमानः इति अत्र सन्दर्भः तद् न स्वीकरणीयं, तेलुगु भाषा तेलुगु अभिमानः इति। तत्र तत् सा स्थितिः यत् भवति तत् हृदयस्थानं भवति। अतः हृदये भक्तिः इति वदन्ति, अत्र शिरसि ज्ञानम् इति वदन्ति, कुण्डलिनी शक्ति इति वदन्ति। अत्र यदि ध्यानं करोति ज्ञानप्राप्तिः, अत्र हृदयस्थाने यदि भगवतः सङ्कल्पं कृत्वा ध्यानं करोति तत् प्रेम। ओके, भगवतः सह प्रेम सम्पादनार्थम्, आत्मीयता सम्पादनार्थं हृदयस्थाने भगवन्तं पश्यति। यदि ज्ञान सम्पादनम् आवश्यकम्, अत्र उपरि
तत्र सहस्रारचक्रम् इति वदन्ति। एतस्मिन् स्थाने तस्य भगवतः उपरि ध्यानं स्थापयन्ति, अतः पुण्डरीकाक्ष। पुरुषकर्म धर्मप्रधान कर्माणि करोति, कार्याणि करोति। पुरुषाकृतिः, तस्य आकृतिः एव धर्मसमानः। अनन्तरं रुद्रो बहुशिरा बभ्रुः विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतस्थाणुः वरारोहो महातपाः। रुद्रः, तर्हि सर्वे जानीमः सामान्यतः शिवं, परमशिवं महादेवं रुद्रः इति वदन्ति। एतस्य सामान्यतया रुद्रः इति शब्दस्य अर्थः कः इत्युक्ते दुःखं दुःखकारणमपि दूरं करोति। ओके, सः नाशयति, दुःखकारणं नाशयति इति रुद्रः। बहुशिराः, यदि भवतां सर्वेषाम् एतावत् मन्त्रपुष्पस्य यदि परिचयः भवति, तत्र सहस्रशीर्षाः पुरुषाः इति तत्र पठन्ति, इत्युक्ते तस्य सहस्रशीर्षाः सन्ति इति, इत्युक्ते बहुशिराः इति। अत्र तस्य अधिक, इत्युक्ते सर्वेषां, अत्र जनानां सर्वेषामपि शिरः तस्य एव इत्यपि वक्तुं शक्नुमः। बभ्रुः इत्युक्ते लोकान् सः वहति, धरिंचेवाडु, ओके, लोकान् सः वहति। विश्वयोनिः, योनिः इत्युक्ते जन्मकारणम् इति जानन्ति। विश्वयोनिः इत्युक्ते विश्वस्य जननकारणम्। भगवान् एव चिन्तितवान्, एषा भूमिः एका भवतु, अत्र एतस्यापि भूमिः अपि स्वर्गं भवतु इति भगवतः अपेक्षा। स्वर्गम् इत्युक्ते किं, कुत्रापि अस्ति इति न, तत्र किं कापि बाधा नास्ति, तत्र चिन्ता नास्ति, किमपि नास्ति। तादृशं भवतु भूमिः इति भगवान् निर्माणं कृतवान्। किन्तु तथा अस्ति वा? भूमौ जनाः सर्वेपि यत्किमपि कारणं कृत्वा दुःखं दुःखं दुःखं। कुत्र अस्ति भूमौ प्रशान्तिः, पीस् कुत्र अस्ति, शान्तिः कुत्र अस्ति? नास्ति किल। अतः भगवान् किमर्थम् एतस्य पृथ्वेः निर्माणं किमर्थं कृतवान्, पृथ्वेः सृष्टिं किमर्थं कृतवान् इत्युक्ते एषा पृथिवी अपि स्वर्गमयं भवतु इति। किन्तु कथं भवति? अत्र ये जनाः सन्ति, जनानां व्यवहारेण एव। इदानीं कस्यचित् कलाशालायाः उत्तमनाम अस्ति इत्युक्ते किं कलाशालायाः उत्तमनाम? तत्र पठिताः बालाः यदि उत्तमं श्रेणीं प्राप्नुवन्ति, कलाशालायाः नाम उत्तमं। तदा पृथ्वी मध्ये, पृथिव्यां ये जनाः स्मः, वयम् अस्माकं व्यवहारे यदि तत्र उत्तम उन्नत गतिः यदि भवति, अस्माकं व्यवहारः यदा आदर्शप्रायं भवति, तदा भूमेः अपि औन्नत्यं भवति। ओके, अत्र विश्व योनिः इत्युक्ते विश्वनिर्माणस्य कारकः सः एव। शुचिश्रवाः, वयं पूर्वं महाश्वनः इत्यपि तत्र एकं शब्दं पठितवन्तः। महाश्वनः इत्युक्ते विपरीतध्वनिः इत्युक्ते तत्र तदेव वयं तस्य अन्तरार्थं किं दृष्टवन्तः? वेदः इति, इत्युक्ते तस्य विपरीतम् इत्युक्ते ग्रेट्नेस्, औन्नत्यम्। अतः वेदस्य ध्वनिः। अत्रापि श्रवः इति अपि ध्वनिः इत्येव अर्थः। शुचिश्रवः इत्युक्ते निर्मलः श्रवः। निर्मलश्रवः इत्युक्ते किं? कीर्तिः इत्युक्ते श्रोतुम् अस्माकं श्रवणेन आनन्दः भवतु इति। तादृशः शुचिश्रवः अपि भगवान् एव। अमृतः, तस्य मृतिः मरणं नास्ति। शाश्वतस्थाणुः, स्थाणुः सर्वदा एकरीत्या एव भवति। स्थाणुः इत्युक्ते तस्य परिवर्तनं नास्ति। ओके, सर्वदा अपि इदानीम् अस्मिन् काले अस्मिन् समये तत्र अधिकं तत्र प्रेम्णा वदति, अनन्तरं प्रेम्णा न वदति इति परिवर्तनं तस्मिन् नास्ति इति। वरारोहः इत्युक्ते तस्य
तस्य आरोहणम् इत्युक्ते तस्य स्थानं सः यदि उन्नतस्थाने अस्ति इति यत् चिन्तयामः तस्य समीपं गन्तुम् अस्माकं यदि प्रयत्नं कुर्मः सः प्रयत्नः अपि सः एव प्रयत्नेऽपि सः एव अस्ति इति। महातपाः महातपाः इत्युक्ते किम् उत्तमतपः इत्युक्ते भगवान् तपः करोति वा तपः करोति तपः इति शब्दस्य कः अर्थः वस्तुतः तप्यते इत्युक्ते तत्र शरीरं सर्वमपि उष्णं दग्धं करोति इति अर्थः। पूर्वकाले तपस् इति शब्दः कुत्र आगतः इत्युक्ते ते आहारादिकं विना निद्रा इत्यादिकं विना भगवद्दर्शनार्थं तपः कृतवन्तः इति तथा वदन्ति। तस्य किमर्थं तथा इत्युक्ते भगवद्दर्शनं भवति इति। तपः तपयति स्वदेहम् इति तपः। ओके यः तपयति सः तपस्वी। ओके तर्हि अत्र भगवान् किं करोति इत्युक्ते तपः एव तस्य ज्ञानम्। ओके भगवान् तपः करोति इत्युक्ते सः तपस्वरूपः इत्युक्ते कः अर्थः सः ज्ञानस्वरूपः सः ज्ञानी इति अर्थः। ओके रुद्रो इत्युक्ते तत्र एकमेकं पुनः पश्यामः। दुःखनाशकः बहुशिराः इत्युक्ते बहवः शिराः सन्ति बभ्रुः लोकान् सः वहति विश्वयोनिः विश्व सृष्टेः कारणं प्रपञ्चस्य सृष्टेः कारणं सः एव। शुचिस्रवाः इत्युक्ते निर्मल कीर्तिमान् इत्युक्ते तस्य किमपि दोषः नास्ति। ओके तादृश स्वच्छ कीर्तिः तस्य अस्ति। अमृतः मृतः न मृतः शाश्वतः स्थाणुः परिवर्तनं नास्ति सर्वदा एकरीत्या सः रक्षते। वरारोहः उत्तमस्थानं जनाः यत् स्थानं प्राप्तुम् इच्छन्ति तादृशं स्थानं सः एव। महातपाः उत्तम तपः उन्नत तपः करोति इति। एवम् अवगच्छति खलु? अस्तु। सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गः वेदाङ्गो वेदवित् कविः। सर्वगः ओके इत्युक्ते सर्वत्र गच्छति इत्युक्ते गच्छति इत्युक्ते सर्वं परिशीलयति। ओके सर्वत्र इति एकः अर्थः। अनन्तरं सर्वगमनस्यापि कारणं सः एव। इदानीं सर्वमपि यत्किमपि प्रपञ्चे भवति एतस्य सर्वस्यापि कारणं सः एव। अत्र इदानीं एतद् वैरस् किमपि प्रचलति किमर्थम्? एतदपि भगवतः एव अत्र प्लान् अस्ति। किमर्थं तस्य प्लान् अस्ति? पृथिवी इत्युक्ते एतस्य भूमेः उपरि किमपि चेञ्ज् आवश्यकम् इत्युक्ते परिवर्तनम् आवश्यकम्। परिवर्तनम् आनेतुम् एतदेकं कृमिं सः तत्र भूमौ त्यक्तवान्। अतः भगवतः यादृशं परिवर्तनम् आवश्यकं तस्य प्राप्तिपर्यन्तं सः प्रयत्नान् कुर्वन्नेव भवति। अतः अत्र सर्वगः सर्वगमनम् अपि परिशीलयति इति। सर्वविद्भानुः इत्युक्ते सर्वं सः जानाति अपि च भानुः भा इति शब्दस्य प्रकाशः प्रकाशस्वरूपः। ओके विश्वक्सेनः इत्युक्ते तस्य विशेष सैन्यम् अस्ति। तत् सैन्यम् अपि कीदृशम् इत्युक्ते कोऽपि तत् सैन्यं पराजितुं न शक्नोति। वयं
यत्किमपि कार्यं भवति चेत् विघ्नेश्वरम् इत्युक्ते विनायकं प्रार्थयामः। किमर्थं? सः विघ्नान् हन्ति, विघ्नान् सः दूरं करोति इति। एवमेव विष्णुभक्ताः विश्वक्सेनं प्रार्थयन्ति। विश्वक्सेनः तेषां विनायकसमानः। किमर्थम् इत्युक्ते विश्वक्सेनः बहु समर्थः इति। तस्य विशालं सैन्यम् अस्ति। तत् सैन्यं कोऽपि पराजितुं न शक्नोति इति तस्य विश्वक्सेनः इति अपि भगवान् एव। जनार्दनः इत्यत्रापि अत्र पुनः अर्थद्वयं भवति। इत्युक्ते जनाः यदि प्रार्थनां करोति, ओके, तेषां प्रार्थनां सः अङ्गीकरोति, जनानां प्रार्थनां स्वीकरोति इति एकः अर्थः। जनेषु दुष्टजनाः ये भवन्ति तेषां मर्दनं करोति इत्युक्ते नाशनं करोति इति अर्थद्वयमपि अस्ति। एकस्य जनार्दनः इति महाप्राणम् इति वदन्ति। वेदः इत्युक्ते वयं बहुवारं पठितवन्तः ज्ञानी इति। इत्युक्ते वेदानां निर्माणम् एषः एव कृतवान्। वेदे कः विषयः अस्ति, सः विषयः अपि एतस्य विषयः एव अस्ति। वेदवित् इत्युक्ते वेदं जानाति। अनन्तरम् अव्यङ्गः इत्युक्ते अव्यङ्गः इत्युक्ते अव्यङ्गः इत्युक्ते अज्ञानम्, अव्यङ्गः अन्टे ज्ञानं, ज्ञानेन परिपूर्णः। वेदाङ्गः वेदम् एषः एव। तर्हि वेदेषु एकः अङ्गः अस्ति, वेदाङ्गः अस्ति। वेदाङ्गः कः? वेदाङ्गः अपि एषः एव। वेदे अङ्गाः सन्ति, ते सर्वे अङ्गाः अपि विष्णुः एव। वेदवित् वेदानां परिशीलकः। पूर्वमपि वेदवित् आगतं, पश्यतु। वेदविदव्यङ्गः, तत्रापि एकवारं वेदवित् आगतम्। इदानीं वेदवित् कविः इत्यपि आगतं। तत्र वेदवित् इति शब्दस्य वेदस्य ज्ञानी, वेदं जानाति इति अर्थः। अत्र वेदवित् इति अर्थस्य किं वदन्ति? वेदानां परिशीलकः, परिशीलनं करोति इति वदन्ति। ओके, अत्र सर्वगः सर्वत्र सः गच्छति इत्युक्ते सर्वमपि परिशीलयति, सर्वस्य सर्वमपि सः सर्वगमनस्य कारणं। सर्वगः इत्युक्ते प्रति यत् गच्छति तस्य सर्वस्यापि गमनस्य कारणं सः एव। ओके, सर्वविद् भानुः इत्युक्ते सर्वं जानाति तादृशः प्रकाशरूपः। ओके, अपि च विश्वक्सेनः, विशेषं सैन्यम् अस्य अस्ति इति विश्वक्सेनः। तत् सैन्यं कीदृशम् इत्युक्ते कोऽपि तत् सैन्यं पराजितुं न शक्नोति। जनार्दनः, यः अर्दनं करोति, यः प्रार्थनां करोति, तेषां प्रार्थनां सः तत्र पूरयति इत्युक्ते वस्तुतः अत्र अर्थं केवलं मोक्षम् इति दत्तवन्तः। मोक्षम् इति किमर्थं? वयम् अमेरिका गमनम् आवश्यकम् इति पृष्टवन्तः, न दत्तवान् वा? सर्वमपि केचन जनानां कृते अमेरिका गमनमेव मोक्षं किल, अतः तदेव ददाति। अतः तदा वयं यत् यत् प्रार्थयामः तत् सर्वं सः ददाति। ओके, अनन्तरं वेदविदव्यङ्गः इति पश्यतु, तत्र पदं सम्यक्। वेदविदव्यङ्गः इति अस्ति इत्युक्ते वेदवित् अव्यङ्गः। वेदवित् इत्युक्ते वेदस्वरूपः, वेदान् जानाति। अव्यङ्गः ज्ञानस्वरूपः इत्युक्ते ज्ञानेन परिपूर्णः। व्यङ्गः इत्युक्ते व्यङ्गः इत्युक्ते तत्र ज्ञानेन
न परिपूर्णः अव्यङ्गः इत्युक्ते ज्ञानेन परिपूर्णः वेदाङ्गः वेदः एषः एव वेदाङ्गः अपि एषः एव वेदवित् वेदानां परिशीलकः कविः भूत भविष्यत् सर्वं जानाति कवि इति शब्दस्य अर्थः भूतं भविष्यत् अपि सः जानाति इति इत्युक्ते भूतदर्शक दार्शनिकः इति वदन्ति कवि अस्तु अन्यदेकं श्लोकम् उक्त्वा अत्र स्थापयामि लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्द्रंशश्चतुर्भुजः कविः इति पूर्वम् आगतं तदेव पुनः अत्र दत्तवान् लोकाध्यक्षः सर्वलोकानाम् अध्यक्षः प्रेसिडेंट सुराध्यक्षः देवतानाम् अध्यक्षः धर्माध्यक्षः इत्युक्ते धर्मस्य अध्यक्षः इत्युक्ते कः अर्थः धर्मस्य अध्यक्षः ये धर्मं पालयन्ति तेषां कृते यत् फलं दातव्यं तत् फलं ददाति तादृशः अतः धर्माध्यक्षः कृताकृतः इत्युक्ते कार्यरूप स्वरूपः इत्युक्ते कार्यमपि सः एव कारणमपि सः एव इत्युक्ते कार्यम् इत्युक्ते किं पश्यतु तत्र किमपि भारतदेशे किमपि कार्यम् अस्ति ओके तत् कार्यमपि सः एव ओके तत्र गमनं तत्र गन्तव्यं गमनम् इति कार्यं तत्र किमर्थं गच्छति तत्र किमपि कार्यक्रमः अस्ति अतः गच्छति तत् कारणमपि भगवान् एव एतस्य गमनकार्यमपि भगवान् एव जानन्ति वा कारणं कार्यम् इति द्वयमपि वयम् उद्योगं कुर्मः किमर्थम् उद्योगं कुर्मः धनसम्पादनार्थम् उद्योगं कुर्मः उद्योगमपि भगवान् एव तत् धनमपि सः एव धनमिति कारणमपि तत् सः एव वयं यत् तत् सम्पादनार्थं यत् कार्यं कुर्मः तत् कार्यमपि सः एव एतत् अन्ते किं चिन्तयन्ति भवन्तः यद् विष्णुसहस्रनाम समाप्ति अनन्तरं वा समाप्तिपर्यन्तम् अस्माकं मन्दं किं ज्ञानं भवेत् सर्वमपि भगवान् एव इति ज्ञानम् अस्माकं वर्धेत वयं सामान्यतया जानीमः किन्तु तस्मिन् विषये तावत् दृष्टिः न भवति किन्तु कान्शियस्लि इत्युक्ते अस्माकं चैतन्यम् अस्माकं चिन्तनं तथा भवेत् सर्वमपि तस्य एव इति चिन्तनमपि सर्वदा भवतु इति वदति चतुरात्मा इत्युक्ते अत्र ब्रह्मा विष्णु महेश्वरः इति वस्तुतः त्रयमिति वदन्ति निराकारः इत्युक्ते ब्रह्मा विष्णु महेश्वरः इति आकाराणि उक्तवान् यः कोऽपि यदि आकारं विनापि पूजां करोति सः निराकारः अपि एषः एव अतः चतुरात्मा इत्युक्ते एतत् चत्वारि अपि आत्मा एषः एव चतुर्व्यूहः उत्पत्ति स्थिति नाश रक्षणम् ओके एतानि चत्वारि अपि व्यूहः इत्युक्ते किम् अत्र प्लान् इति नास्ति तत्र स्टाटस् किमपि तत्र पदवी तत् चत्वारि पदवी अपि एषः एव निर्वाहकः चतुर्द्रंष्ट्रः दंष्ट्रः इत्युक्ते दन्ताः चतुर्द्रंष्ट्राः इत्युक्ते नृसिंहः अर्ध मानवः अर्धसिंहः अस्ति तस्य दन्ताः तत्र चत्वारि इति वदन्ति चतुर्भुजः एतस्य चत्वारः भुजाः सन्ति इति चतुर्भुजः एकवारम् अद्य उक्तान् श्लोकान् एकैकः किमपि प्रथमं चत्वारि एकवारं वदति वा उत्पत्ति नाशनं स्थिति उत्पत्ति स्थिति नाश रक्षण स्थिति रक्षण एकं न वा नास्ति तदेव किल
अत्र पश्यतु एतत् किमर्थम् इत्युक्ते अहं पूर्वमपि अत्र चत्वारि आत्मा इति उक्तवती पश्यतु अत्र चतुर्थमपि अत्र ब्रह्मा विष्णु महेश्वर इति उक्त्वा निराकार इत्यपि उक्तवान् यतः यदि आकारं नास्ति चेत् भगवान् नास्ति वा यदि ये इच्छन्ति ते आकारं कल्पयन्ति यदि आकारं न कल्पयन्ति चेत् अतः चत्वारः तत्र यदि आत्मानः सन्ति तानि चत्वारि अपि चत्वारि व्यूहाः चतुर्णामपि चत्वारि कार्याणि अतः स्थितिः इत्युक्ते केवलं तस्य उत्पत्ति अनन्तरं सः केवलं तस्य तत्र गमनं सः केवलं तत्र भवति अग्रे तस्य जीवनं सर्वमपि रक्षणम् अन्यः करोति इति अत्र चत्वारि व्यूहाः चत्वारः इति उक्तवन्तः ओके एतद्विषये शङ्करभाष्ये अपि यत्किमपि अस्य अहं किञ्चित् वक्तुम् इच्छामि पश्यामः यावत् समयः अङ्गीकरोति तावत् अत्र सर्वङ्गः जनार्दनः इति अहम् एकम् उक्तवती ओके अत्र विषयद्वयमस्ति दुर्जनान् तत्र नाशयति इति एकः अर्थः अस्ति अपि च अन्यः अर्थः अस्ति सः ये जनाः तं प्रार्थयन्ति तेषां रक्षणं करोति इति न अन्यतो अस्ति दष्ट्रा अनु इति वेदवाक्यम् इति वेद अङ्गः ओके वेदाङ्गः इत्युक्ते वेदेषु अङ्गभूतः इत्यपि अस्ति कविः पश्यतु कविर्मनीषी इत्यादि मन्त्रवर्णनम् अहम् अनन्तरं कदाचित् वदामि एतदहम् एकत्र लिखित्वा अनन्तरं वदामि शङ्करभाष्ये प्रति नाम्नः अपि एकमेकं वेदतः एकमेकं सः महोदयः सूक्तिं लिखितवान् तदपि वयं कदाचित् सावधानं पश्यामः सर्वगः सर्वत्र सः तत्र गमनं करोति इति न गमनस्य अपि हेतुः कारणं सः एव इति वर आरोहण अस्य इति वरारोहः ओके वरारोहणम् इत्युक्ते किं पश्यतु वरम् आरोहणं यस्मिन् इति आरोहणं वरम् इत्युक्ते आरोहणम् इत्यपि उत्तमलक्षणम् आरोहणम् इत्युक्ते किं कुत्र आरोहणम् इति कथनेनैव उपरि उन्नतस्थानम् इति ज्ञायते किल आरोहणं वरम् इत्युक्ते वयं यदि आरोहणं कुर्मः तत्र भगवान् अस्माकं संरक्षणं करोति तस्य स्थानं सः नयति अन्यदपि अत्र एकं तु स्मरन्तु भगवतः चिन्तनं भगवतः स्मरणं भगवतः स्थानप्राप्तिः इत्युक्ते एतत् सर्वं त्यक्त्वा गन्तव्यं वा इति चिन्तनं नास्ति अतः अस्माकम् इदानीम् अस्माकं विष्णुसहस्रनामम् एतस्य सङ्कल्पः दैवसङ्कल्पः इति मम किमर्थम् आनन्दः भवति इत्युक्ते अत्र विष्णुसहस्रनामस्तोत्रे वयं यत् पठामः तत् सर्वमपि पुरुषोत्तमप्राप्तियोगे अपि आगच्छति भगवद्गीतायाम् ओके अत्र आरोहणम् एकमेकं स्थानम् अत्र तत्र स्थाने सः अस्ति तस्य स्थानस्य वर्णनं विष्णुसहस्रनाम मध्ये करोति तत् स्थानं किं तत् स्थानं वयं किमर्थं गच्छामः अस्माकम् आवश्यकता किमस्ति ओके इति एकम् अनन्तरं यदि गन्तुम् इच्छामः कथं गन्तव्यं किमर्थं गन्तव्यं कथं गन्तव्यम् इति वदति भगवद्गीता